वन्दे वाञ्छितलभाय चन्द्रार्ककृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। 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 वन्दे वाञ्छितलभाय चन्द्रार्ककृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं।
वन्दे वाञ्छितलाभाय चन्द्राद्रिकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं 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 वन्दे वाञ्छितलाभाय चन्द्राद्रिकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं
वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं वन्दे वाञ्छितलाभाय चन्द्रार्कतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। लाइक करें, शेयर करें और सब्सक्राइब करें। आप पर माँ की दुआ बनी रहे।